ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकं 15 श्लोका 9 इति सुविदितवेद्याम्। इति सुविदितवेद्यां देवहे देवहूतिं। देवहे देवहूतिम्। इति सुविदितवेद्यां देवहे देवहूतिम्। इति सुविदितवेद्यां देवहे देवहूतिम्। कृतनुतिं कृतनुतिम् अनुगृह्य अनुगृह्य कृतनुतिमनुगृह्य कृतनुतिमनुगृह्य त्वं गतः योगिसङ्घैः योगिसङ्घैः त्वं गतो योगिसङ्घैः त्वं गतो योगिसङ्घैः कृतनुतिमनुगृह्य त्वं गतो योगिसङ्घैः कृतनुतिमनुगृह्य त्वं गतो योगिसङ्घैः इति सुवदितवेद्यां देवहे देवहूतिं कृतनुतिमनुगृह्य त्वं गतो योगिसङ्घैः। इति सुविदितवेद्यां देवहे देवहूतिं कृतनुतिमनुगृह्य त्वं गतो योगिसङ्घैः। विमलमतिः अथ असौ विमलमतिः अथ असौ विमलमतिरथासौ विमलमतिरथासौ भक्तियोगेन मुक्ता भक्तियोगेन मुक्ता विमलमतिरथासौ भक्तियोगेन मुक्ता विमलमतिरथासौ भक्तियोगेन मुक्ता त्वम् अपि जनहितार्थं त्वम् अपि जनहितार्थं त्वमपि जनहितार्थं त्वमपि जनहितार्थं वर्तसे वर्तसे प्राक् उदीच्यां प्राक् उदीच्यां प्रागुदीच्यां प्रागुदीच्यां वर्तसे प्रागुदीच्यां वर्तसे प्रागुदीच्यां त्वमपि जनहितार्थं वर्तसे प्रागुदीच्यां त्वमपि जनहितार्थं वर्तसे प्रागुदीच्यां विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थं वर्तसे प्रागुदीच्यां विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थं वर्तसे प्रागुदीच्याम्। इति सुविदितवेद्यां देवहे देवहूतिं कृतनुतिमनुगृह्य त्वं गतो योगिसङ्घैः। इति सुविदितवेद्यां देवहे देवहूतिं कृतनुतिमनुगृह्य त्वं गतो योगिसङ्घैः। विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थं वर्तसे प्रागुदीच्यां विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थं वर्तसे प्रागुदीच्याम्। इति सुविदितवेद्यां देवहे देवहूतिं कृतनुतिमनुगृह्य त्वं गतो योगिसङ्घैः विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थं वर्तसे प्रागुदीच्याम्। इति सुविदितवेद्यां देवहे देवहूतिं कृतनुतिमनुगृह्य त्वं गतो योगिसङ्घैः विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थं वर्तसे प्रागुदीच्याम्। इति सुविदितवेद्यां देवहे देवहूतिं कृतनुतिमनुगृह्य त्वं गतो योगिसङ्घैः विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थं वर्तसे प्रागुदीच्याम्। इति सुविदितवेद्यां देवहे देवहूतिं कृतनुतिमनुगृह्य त्वं गतो योगिसङ्घैः विमलमतिरथासौ
भक्तियोगेन मुक्ता त्वमपि जनहितार्थं वर्तसे प्रागुदीच्याम्